Chapter 5 Srimad Bhagavad Gita. Om Shri Paramatmane Namaha. Ada Panjamodhyayah Karma Sannyasa Yogaha. Arjuna Uvacha Sannyasam Karmanam Krishna Punariyoganja Samsasi Yaccheyayeta yorekam tanme bruhi shunischitam. Shri Bhagawanuvacha Sannyasa karma yogascha nishreyasakaravubhau tayostu karma sannyasad karma yogo vishishyate niyasalitya sannyasi योनद्वेषिण कांक्षति विद्वन्त्वोगी महाबाहो शुगं बन्धान् प्रमुच्यते सांख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्तिदः सम्यक् उपयो विण्टते फलं यः सांख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमत्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषं निमिषं नभि इन्द्रियाणि इन्द्रियार्थेषु वर्धन्त हि धारयन् ब्रह्मण्याताय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवं हसाद् कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निवर्तते सर्वकर्माणि मनसा सन्न्यस्यास्ते शुकं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न गच्छृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नागच्छृत्वं नागत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन दुदचज्ञानं येषां चातिदमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशाय तत्परम्. Thank you.